श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। दशकं 44 नामकरणं जातकफलकथनं। गूढं वसुदेवगिरा कर्तुं ते निष्क्रियस्य संस्कारान् हृद्गतहोरातत्वो गर्गमुनिः त्वद्गृहं विभो गतवान्। नन्दोधनन्दितात्मा वृन्दिष्टं मानयन्नमुं यमिनां मन्दस्मितार्द्रमूचे त्वत्संस्कारान् विधातुम् उत्सुकधीः। यदुवंशाचार्यत्वात् सुनिभृतमिदम् आर्यकार्यम् इति कथयन् गर्गो निर्गतपुलकः चक्रे तव साग्रजस्य नामानि। कथमस्य नाम कुर्वे सहस्रनाम्नो ह्यनन्दनाम्नो वा इति नूनं गर्गमुनिः चक्रे तव नाम रहसि विभो। कृषिधातुनकाराभ्यां सत्तानन्दात्मतां किलाभिलपते जगदखकर्षित्वं वा कथयत् ऋषिः कृष्णनाम ते व्यतनोत्। अन्यांश्च नामभेदान् व्याकुर्वन् अग्रजे च रामादीन् अतिमानुषानुभावं न्यगदत्त्वाम् अप्रकाशयन् पित्रे। स्निह्यति यस्तव पुत्रे मुह्यति सनमायिकैः पुनः शोकैः द्रुह्यति यस्य तु नश्येत् इत्यवदत्ते महत्त्वं ऋषिवर्यः। जेष्यति बहुतरदैत्यान् नेष्यति निजबन्धुलोकम् अमलपदं श्रोष्यति सुविमलकीर्तिरस्येति भवद्विभूतिं ऋषिरुचे। अमुनैव सर्वदुर्गं तरितास्थकृतास्थम् अत्र तिष्ठध्वं हरिरेवेत्यनभिलपन् इत्यादि त्वाम् अवर्णयत् स मुनिः। गर्गेऽथ निर्गतेऽस्मिन् नन्दितनन्दादिनन्द्यमानस्त्वं मद्गदमुद्गतकरुणो निर्गमय श्रीमरुत्पुराधीश। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। श्रीहरये नमः श्रीहरे नमः श्रीहरये नमः।